श्री सुब्रह्मण्य सहस्रनाम स्तोत्रम्। अथ श्री सुब्रह्मण्य सहस्रनाम स्तोत्रम्। ध्यानं ध्याये षण्मुखमिन्दुकोटिसदृशं रत्नप्रभाशोभितं बालार्कद्युतिषट्किरीटविलसत्केयूरहारान्वितं कर्णालम्बितकुण्डलप्रविलसद्गण्डस्थलाशोभितं काञ्चीकङ्कणकिङ्किणीरवयुतं शृङ्गारसारोदयं ध्याये दीप्सितसिद्धिदं शिवसुतं श्रीद्वादशाक्षं गुहं केटं कुक्कुटमङ्कुशं च वरदं पाशं धनुश्चक्रकं वज्रं शक्तिमसिं त्रिशूलमभयं दोर्भिर्धृतं षण्मुखं देवं चित्रमयूरवाहनगतं चित्राम्बरालङ्कृतम्। अत स्तोत्रम्। अचिन्त्यशक्तिरणगस्त्वक्षोभ्यस्त्वपराजितः अनाथवत्सलो मोघस्त्वशोकोऽप्यजरो भयः अप्युदारोह्यगहरस्वग्रगण्यो द्रिजासुतः अनन्तमहिमापारोऽनन्तसौख्यप्रदो व्ययः अनन्तमोक्षदोनादिरप्रमेयोऽक्षरोच्युतः अकल्मषोऽभिरामोऽग्रदुर्यश्चामितविक्रमः अनाथनाथो ह्यमलो ह्यप्रमत्तोऽमरप्रभुः अरिन्दमोऽखिलाधारस्त्वणिमादिगुणोऽग्रणीः अचञ्चलोऽमरस्तुत्यो ह्यकलङ्कोऽमिताशनः अग्निभूरणवद्याङ्गो ह्यद्भुतोऽभीष्टदायकः अतीन्द्रियो प्रमेयात्मा ह्यदृश्यो व्यक्तलक्षणः आपद्विनाशकस्त्वार्य आद्य आगमसंस्तुतः आर्तसंरक्षणस्त्वाद्य आनन्दस्त्वार्य सेवितः आश्रितेष्टार्थवरद आनन्द्यार्थफलप्रदः आश्चर्यरूप आनन्द आपन्नार्तिविनाशनः इभवक्त्रानुजस्त्विष्ट इभासुरहरात्मजः इतिहासश्रुतिस्तुत्य इन्द्रभोगफलप्रदः इष्टापूर्तफलप्रार्तिरिष्टेष्टवरदायकः इहामुत्रेष्टफलद इष्टदस्त्विन्द्रवन्दितः ईडनीयस्त्वीशपुत्र ईप्सितार्थप्रदायकः इति भीतिहरश्चेड्य ईशनात्रयवर्जितः उदारकीर्तिरुद्योगी चोत्कृष्टोरुपराक्रमः उत्कृष्टशक्तिरुत्साह उदारश्चोत्सवप्रियः उज्जृम्भ उद्भवश्चोग्र उदग्रश्चोग्रलोचनः उन्मत्त उग्रशमन उद्वेगग्नोरगेश्वरः उरुप्रभावश्चोदीर्ण उमापुत्र उदारदीः ऊर्ध्वरेतः सुतस्तूर्ध्वगतिदस्तूर्जपालकः ऊर्जितस्तूर्ध्वगस्तूर्ध्व ऊर्ध्वलोकैकनायकः ऊर्जिवाणूर्जितोदार ऊर्जितोर्जितशासनः ऋषिदेवगणस्तुत्य ऋणत्रयविमोचनः ऋजुरूपो ऋजुकरः ऋजुमार्गप्रदर्शनः ऋतम्बरो ऋजुप्रीत ऋषभस्पृद्धिदस्पृतः लुलितोद्धारको लूतभवपाशप्रभञ्जनः येनाङ्कधर सत्पुत्र एक येनो विनाशनः ऐश्वर्यदश्चैन्द्रभोगी चैतिह्यश्चैन्द्रवन्दितः ओजस्वी चौषधिस्थानमोजोदश्चौदनप्रदः औदार्यशील औमेय औग्र औन्नत्यदायकः औदार्य औषधकर औषधं चौषधाकरः अंशुमाल्यंशुमालीड्य अम्बिकातनयोन्नदः अन्धकारिसुतोऽन्धत्वहारी चाम्बुजलोचनः अस्तमायुमराधीशो ह्यस्पष्टोस्तोकपुण्यदः अस्तामित्रोऽस्तरूपश्चास्खलत्सुगतिदायकः कार्तिकेयः कामरूपः कुमारः क्रौञ्चदारणः कामदः कारणं काम्यः कमनीयः कृपाकरः काञ्चनाभः कान्तियुक्तः कामी कामप्रदः कविः कीर्तिकृत्कुक्कुटधरः कूटस्थः कुवलेक्षणः कुङ्कुमाङ्गः क्लमहरः कुशलः कुक्कुटध्वजः कुशानुसम्भवः क्रूरः क्रूरघ्नः कलितापहृत् कामरूपः कल्पतरुः कान्तः कामितदायकः कल्याणकृत्क्लेशनाशः कृपालुः करुणाकरः कलुषघ्नः क्रियाशक्तिः कठोरः कवचीकृति कोमलाङ्गः कुशप्रीतः कुत्सितघ्नः कलाधरः। ख्यातः केटधरः खड्गी खट्वाङ्गी कलनिग्रहः ख्यातिप्रदः केचरेशः ख्यातेहः केचरस्तुतः करतापहरस्वस्थः केचरः केचराश्रयः कण्डेन्दुमौलितनयः केलः केचरपालकः कस्तलः खण्डितार्कश्च केचरी जनपूजितः गाङ्गेयो गिरिजापुत्रो गणनाथानुजो गुहः गोप्ता गीर्वाणसंसेव्यो गुणातीतो गुहाश्रयः गतिप्रदो गुणनिधिः गम्भीरो गिरिजात्मजः गूढरूपो गदकरो गुणाधीशो गुणाग्रणीः गोदरो गहनो गुप्तो गर्वज्ञो गुणवर्धनः गुह्यो गुणज्ञो गीतिज्ञो गतातङ्को गुणाश्रयः गद्यपद्यप्रियो गुण्यो गौस्तुतो गगनेचरः गणनीयचरित्रस्य गतक्लेशो गुणार्णवः गुणिताक्षो गृणिनिधिर्गणगम्भीरघोषणः घण्टानादप्रियो घोषो घोरागौगविनाशनः गणानन्दो घर्महन्ता घृणावान् दृष्टिपातकः घृणी घृणाकरो घोरो घोरदैत्यप्रहारकः घटितैश्वर्यसन्दोहो गणातो गणसङ्क्रमः चित्रकृच्चित्रवर्णश्च चञ्चलश्च फलद्युतिः चिन्मयश्चित्स्वरूपश्च चिरानन्दश्चिरन्तनः चित्रकेलिश्चित्रतरश्चिन्तनीयश्चमत्कृतिः चोरग्नश्चतुरश्चारुश्चामीकरविभूषणः चन्द्रार्ककोटिसदृशश्चन्द्रमौलितनूभवः चादिताङ्गश्चद्महन्ता चेदिताखिलपातकः चेदीकृततमः क्लेशश्छत्रीकृतमहायशाः चादिताशेषसन्तापश्चुरितामृतसागरः चन्नत्रैगुण्यरूपश्च चातेहश्चिन्न संशयः छन्दोमयश्चन्दगामी छिन्नपाशश्च विच्छदः जगद्दितो जगत्पूज्यो जगज्ज्येष्ठो जगन्मयः जनको जानवीसूनुर्जितामित्रो जगद्गुरुः जयी जितेन्द्रियो जैत्रो जरामरणवर्जितः ज्योतिर्मयो जगन्नाथो जगज्जीवो जनाश्रयः जगत्सेव्यो जगत्कर्ता जगत्साक्षी जगत्प्रियः जम्बारिवन्द्यो जयदो जगज्जनमनोहरः जगदानन्दजनको जनजाड्यापकारकः जपाकुसुमसङ्काशो जनलोचनशोभनः जनेश्वरो जितक्रोधो जनजन्मनिबर्हणः जयदो जन्तुतापग्नो जितदैत्यमहाव्रजः जितमायो जितक्रोधो जितसङ्गो जनप्रियः जञ्जानिलमहावेगो जरिताशेषपातकः जर्जरीकृतदैत्यौघो जल्लरीवाद्यसम्प्रियः ज्ञानमूर्तिर्ज्ञानगम्यो ज्ञानी ज्ञानमहानिधिः टङ्कारनृत्तविभवः टङ्कवज्रध्वजाङ्कितः टङ्किताखिललोकश्च टङ्कितैनस्तमो रविः डम्बरप्रभवो डम्बो डम्बो डमरुकप्रियः डमरोत्कटसन्नादो डिम्बरूपस्वरूपकः डक्कानादप्रीतिकरो डालितासुरसङ्कुलः डौकितामरसन्दोहो डुण्डिविघ्नेश्वरानुजः तत्त्वज्ञस्तत्त्वगस्तीव्रस्तपोरूपस्तपोमयः त्रयीमयस्त्रिकालज्ञस्त्रिमूर्तिस्त्रिगुणात्मकः त्रिदशेषस्तारकारिस्तापघ्नस्तापसप्रियः तुष्टिदस्तुष्टिकृत्तीक्ष्णस्तपोरूपस्त्रिकालवित् स्तोतास्तव्यस्तव प्रीतस्तुतिस्तोत्रं स्तुतिप्रियः स्थितस्थायी स्थापकश्च स्थूलसूक्ष्मप्रदर्शकः स्तविष्टस्तविरस्थूलस्थानदस्थैर्यदस्थिरः दान्तो दयापरो दाता दुरितघ्नो दुरासदः दर्शनीयो दयासारो देवदेवो दयानिधिः दुरादर्शो दुर्विगाह्यो दक्षो दर्पणशोभितः दुर्धरो दानशीलश्च द्वादशाक्षो द्विषड्भुजः द्विषट्कर्णो द्विषड्बाहुर्दीनसन्तापनाशनः दन्दशूकेश्वरो देवो दिव्यो दिव्याकृतिर्दमः दीर्घवृत्तो दीर्घबाहुर्दीर्घदृष्टिर्दिवस्पतिः दण्डो दमयिता दर्पो देवसिंहो दृढव्रतः दुर्लभो दुर्गमो दीप्तो दुष्प्रेक्ष्यो दिव्यमण्डनः दुरोदरग्नो दुःखग्नो दुरारिग्नो दिशाम्पतिः दुर्जयो देवसेनेशो दुर्ज्ञेयो दुरतिक्रमः। दम्भो दृप्तश्च देवर्षिर्दैवज्ञो दैवचिन्तकः। धुरन्धरो धर्मपरो धनदो धृतिवर्धनः। धर्मेशो धर्मशास्त्रज्ञो धन्वी धर्मपरायणः। धनाध्यक्षो धनपतिर्धृतिमान्दूतकिल्बिषः। धर्महेतुर्धर्मशूरो धर्मकृद्धर्म विद्रुवः। दाता धीमान् धर्मचारी धन्यो दुर्यो धृतव्रतः। नित्योत्सवो नित्यतृप्तो निर्लेपो निश्चलात्मकः। निरवद्यो निराधारो निष्कलङ्को निरञ्जनः। निर्ममो निरहङ्कारो निर्मोको निरुपद्रवः। नित्यानन्दो निरातङ्को निष्प्रपञ्चो निरामयः। निरवद्यो निरीहश्च निर्दर्शो निर्मलात्मकः। नित्यानन्दो निर्जरेषु निस्सङ्गो निगमस्तुतः। निष्कण्टको निरालम्बो निष्प्रत्यूहो निरुद्भवः। नित्यो नियतकल्याणो निर्विकल्पो निराश्रयः। नेता निधिर्नैकरूपो निराकारो नदीसुतः। पुलिन्दकन्या रमणः पुरुजित् परमप्रियः। प्रत्यक्षमूर्तिः प्रत्यक्षः परेशः पूर्णपुण्यदः। पुण्याकरः पुण्यरूपः पुण्यः पुण्यपरायणः। पुण्योदयः परञ्ज्योतिः पुण्यकृत् पुण्यवर्धनः। परानन्दः परतरः पुण्यकीर्तिः पुरातनः। प्रसन्नरूपः प्राणेशः पन्नगः पापनाशनः। प्रणतार्तिहरः पूर्णः पार्वतीनन्दनः प्रभुः। पूतात्मा पुरुषः प्राणः प्रभवः पुरुषोत्तमः। प्रसन्नः परमस्पष्टः परः परिबृढः परः। परमात्मा परब्रह्म परार्थः प्रियदर्शनः। पवित्रः पुष्टिदः पूर्तिः पिङ्गलः पुष्टिवर्धनः। पापकारी पाशधरः प्रमत्तासुरशिक्षकः। पावनः पावकः पूज्यः पूर्णानन्दः परात्परः। पुष्कलः प्रवरः पूर्वः पितृभक्तः पुरोगमः। प्राणदः प्राणिजनकः प्रतिष्ठः पावकोद्भवः। परब्रह्मस्वरूपश्च परमैश्वर्यकारणम्। परर्दितः पुष्टिकरः प्रकाशात्मा प्रतापवान्। प्रज्ञापरः प्रकृष्टार्थः पृथुः पृथुपराक्रमः। पणीश्वरः पणिवरः पणामणि विभूषणः। फलदः फलहस्तश्च पुल्लाम्बुजविलोचनः। पडुच्चाटितपापौघः पणिलोकविभूषणः। बाहुलेयो बृहद्रूपो बलिष्ठो बलवान् बली। ब्रह्मेश विष्णुरूपश्च बुद्धो बुद्धिमताम्बरः। बालरूपो ब्रह्मगर्भो ब्रह्मचारी बुधप्रियः। बहुश्रुतो बहुमतो ब्रह्मण्यो ब्राह्मणप्रियः। बलप्रथमनो ब्रह्मा बहुरूपो बहुप्रदः। बृहद्भानुतनोद्भूतो बृहत्सेनो बिलेशयः। बहुबाहुर्बलश्रीमान् बहुदैत्यविनाशकः। बिलद्वारान्तरालस्थो बृहच्छक्तिधनुर्धरः। बालार्कद्युतिमान् बालो बृहद्वक्षा बृहद्धनुः। भव्यो भोगीश्वरो भाव्यो भवनाशो भवप्रियः। भक्तिगम्यो भयहरो भावज्ञो भक्तसुप्रियः। भुक्तिमुक्तिप्रदो भोगी भगवान् भाग्यवर्धनः। भ्राजिष्णुर्भावनो भर्ता भीमो भीम पराक्रमः। भूतिदो भूतिकृद्भोक्ता भूतात्मा भुवनेश्वरः। भावको भीकरो भीष्मो भावकेष्टो भवोद्भवः। भवतापप्रशमनो भोगवान् भूतभावनः। भोज्यप्रदो भ्रान्तिनाशो भानुमान् भुवनाश्रयः। भूरिभोगप्रदो भद्रो भजनीयो भिषग्वरः। महासेनो महोदारो महाशक्तिर्महाद्युतिः। महाबुद्धिर्महावीर्यो महोत्साहो महाबलः। महाभोगी महामायी मेधावी मेखली महान्। मुनिस्तुतो महामान्यो महानन्दो महायशाः। महोर्जितो माननिधिर्मनोरथफलप्रदः। महोदयो महापुण्यो महाबलपराक्रमः। मानदो मतिदो माली मुक्तामाला विभूषणः। मनोहरो महामुख्यो महर्धिर्मूर्तिमान्मुनिः। महोत्तमो महोपायो मोक्षदो मङ्गलप्रदः। मुदाकरो मुक्तिदाता महाभोगो महोरगः। यशस्करो योगयोनिर्योगिष्ठो यमिनां वरः। यशस्वी योगपुरुषो योग्यो योगनिधिर्यमी। यतिसेव्यो योगयुक्तो योगविद्योगसिद्धिदः। यन्त्रो यन्त्री च यन्त्रज्ञो यन्त्रवान् यन्त्रवाहकः। यातनारहितो योगी योगीशो योगिनां वरः। रमणीयो रम्यरूपो रसज्ञो रसभावनः। रञ्जनो रञ्जितो रागी रुचिरो रुद्रसम्भवः। रणप्रियो रणोदारो रागद्वेषविनाशनः। रत्नार्ची रुचिरो रम्यो रूपलावण्यविग्रहः। रत्नाङ्गदधरो रत्नभूषणो रमणीयकः। रुचिकृद्रोचमानश्च रञ्जितो रोगनाशनः। राजीवाक्षो राजराजो रक्तमाल्यानुलेपनः। राजद्वेदागमस्तुत्यो रजः सत्त्वगुणान्वितः। रजनीशकलारम्यो रत्नकुण्डलमण्डितः। रत्नसन्मौलिशोभाढ्यो रणन्मञ्जीरभूषणः। लोकैकनाथो लोकेशो ललितो लोकनायकः। लोकरक्षो लोकशिक्षो लोकलोचनरञ्जितः। लोकबन्धुर्लोकदाता लोकत्रयमहाहितः। लोकचूडामणिर्लोकवन्द्यो लावण्यविग्रहः। लोकाध्यक्षस्तु लीलावान् लोकोत्तरगुणान्वितः। वरिष्ठो वरदो वैद्यो विशिष्टो विक्रमो विभुः। विबुधाग्रचरो वश्यो विकल्पपरिवर्जितः। विपाशो विगतातङ्को विचित्राङ्गो विरोचनः। विद्याधरो विशुद्धात्मा वेदाङ्गो विबुधप्रियः। वचस्करो व्यापकश्च विज्ञानी विनयान्वितः। विद्वत्तमो विरोधिघ्नो वीरो विगतराघवान्। वीतभावो विनीतात्मा वेदगर्भो वसुप्रदः। विश्वदीप्तिर्विशालाक्षो विजितात्मा विभावनः। वेदवेद्यो विधेयात्मा वीतदोषश्च वेदवित्। विश्वकर्मा वीतभयो वागीशो वासवार्चितः। वीरध्वंसो विश्वमूर्तिर्विश्वरूपो वरासनः। विशाखो विमलो वाग्मी विद्वान् वेदधरो वटुः। वीरचूडामणिर्वीरो विद्येशो विबुधाश्रयः। विजयी विनयी वेत्ता वरीयान् विरजावसुः। वीरघ्नो विज्वरो वेद्यो वेगवान् वीर्यवान् वशी। वरशीलो वरगुणो विशोको वज्रधारकः। शरजन्मा शक्तिधरः शत्रुघ्नः शिखिवाहनः। श्रीमान् शिष्टः शुचिः शुद्धः शाश्वतः श्रुतिसागरः। शरण्यः शुभदः शर्म शिष्टेष्टः शुभलक्षणः। शान्तः शूलधरः श्रेष्ठः शुद्धात्मा शङ्करः शिवः। क्षितिः कण्ठात्मजः शूरः शान्तिदः शोकनाशनः। षाण्मातुरः षण्मुखश्च षड्गुणैश्वर्यसंयुतः। षट्चक्रस्थः षडूर्मिघ्नः षडङ्गः श्रुतिपारगः। षड्भावरहितः षट्कः षट्शास्त्रस्मृतिपारगः। षड्वर्गदाता षड्ग्रीवः षडरिघ्नः षडाश्रियः। षट्किरीटधरः श्रीमान् षडाधारश्च षट्क्रमः। षट्कोणमध्यनिलयः षण्डत्वपरिहारकः। सेनानी सुभगः स्कन्दः सुरानन्दः सताङ्गतिः। सुब्रह्मण्यः सुराध्यक्षः सर्वज्ञः सर्वदः सुखी। सुलभः सिद्धिदः सौम्यः सिद्धेशः सिद्धिसाधनः। सिद्धार्थः सिद्धसङ्कल्पः सिद्धसाधुः सुरेश्वरः। सुभुजः सर्वदृक्साक्षी सुप्रसादः सनातनः। सुधापतिः स्वयं ज्योतिः स्वयम्भूः सर्वतोमुखः। समर्थः सत्कृतिः सूक्ष्मः सुघोषः सुखदः सुकृत्। सुप्रसन्नः सुरश्रेष्ठः सुशीलः सत्यसाधकः। सम्भाव्यः सुमना सेव्यः सकलागमपारकः। सुव्यक्तः सच्चिदानन्दः सुवीरः सुजनाश्रयः। सर्वलक्षणसम्पन्नः सत्यधर्मपरायणः। सर्वदेवमयः सत्यः सदा मृष्टान्नदायकः। सुधापी सुमतिः सत्यः सर्वविघ्नविनाशनः। सर्वदुःखप्रशमनः सुकुमारः सुलोचनः। सुग्रीवः सुधृतिः सारः सुराराध्यः सुविक्रमः। सुरारिघ्नः स्वर्णवर्णः सर्पराजः सदा शुचिः। सप्तार्चिर्भूसुरवरः सर्वायुधविशारदः। हस्तिचर्माम्बरसुतो हस्तिवाहनसेवितः। हस्तचित्रायुधधरो हृदागो हसिताननः। हेमभूषो हरिद्वर्णो हृष्टिदो हृष्टिवर्धनः। हेमाद्रिभित् हंसरूपो हुङ्कारहतकिल्बिषः। हिमाद्रिजाता तनुजो हरिकेशो हिरण्मयः। हृद्यो हृष्टो हरिसखो हंसो हंसगतिर्हविः। हिरण्यवर्णो हृतकृद्दर्शदो हेमभूषणः। हरप्रियो हितकरो हतपापो हरोद्भवः। क्षेमदक्षेमकृत्क्षेम्य क्षेत्रज्ञ क्षामवर्जितः। क्षेत्रपालक्षमाधार क्षेमक्षेत्रक्षमाकरः। क्षुत्रघ्न क्षान्तिदक्षेम क्षितिभूषक्षमाश्रयः। क्षालिताग क्षितिधर क्षीणः संरक्षणक्षमः। क्षणभङ्गुरसन्नद्ध गणशोभिकपर्दकः। क्षितिभृन्नाथ तनया मुखपङ्कजभास्करः। क्षताहितक्षरक्षन्ता क्षतदोषक्षमानिधिः। क्षपिताखिल सन्तापक्षपाणाथ समाननः। इति नाम्नां सहस्राणि षण्मुखस्य च नारद। यः पठेच्छृणुयाद्वापि भक्तियुक्तेन चेतसा स सद्यो मुच्यते पापैर्मनोवाक्कायसम्भवैः। आयुर्वृद्धिकरं पुंसां स्थैर्यवीर्यविवर्धनम् वाक्येनैकेन वक्ष्यामि वाञ्छितार्थं प्रयच्छति। तस्मात् सर्वात्मना ब्रह्मन् नियमेन जपेत् सुधीः। इति श्रीस्कन्दपुराणे ईश्वरप्रोक्ते ब्रह्मनारदसंवादे श्रीसुब्रह्मण्यसहस्रनामस्तोत्रं सम्पूर्णम्। श्रीगुरुभ्यो नमः।